वीतरागाय नमः। ओम नमो अर्हते भगवते श्रीमती पांच तीर्थंकर गण प्रविष्ट है। शुक्लधार पवित्र सर्वज्ञ सौम्य सिद्ध बुद्ध परमात्मने परम सुखाय तिलक मही व्यक्त है। अनंत सत्सक परिमर्दना है, अनंत दर्शन है, अनंत ज्ञान है, अनंत सुख है, अनंत वीर्य है, लघु संग्रह सत्य ज्ञान सत्य ब्रह्म है। धरानंद बड़ा मंडल मंडता ऋषि अर्घ श्राव का चार प्रमुख चतुसंग उपसर्ग नचना घाति कर्म नचना घाति कर्म नचना अपवादम छिंचिंद्रिय मृत्यम अति सर्वकर्माष्टकम। ओम सुदर्शनमय राजमं चक्रम विक्रम तेजो बल शौर्य वीर शांतिं कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट करोड़ मठ पत द्रोण सम्मानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वम यजमानंदनम सर्वम दुखानहं दहते पच पच कीटम कीटम शीघ्रम शीघ्रम यत्सुखं त्रिशूलकेशु व्याधि वृतन भजितम अभयं क्षेमं आरोग्यं सुस्थिरितो विधीते शिवमस्तो कुलगोत्रधानदानं चन्द्रशां पुष्टेस्तो तुष्टेस्तो समृद्धि नमो संपूर्ण कल्याण मंगल बुद्धो। ओम नमो अर्हते भगवते श्रीमते प्राचीन आशीष दोष कल मध्य मूर्ति नमासी शांतिनाथ शांतिग्रह सर्व पाप विनाशनाय सर्व विघ्न विनाशनाय सर्व रोग मृत्यु विनाशनाय सर्व पग्रह चित्रपत्र विनाशनाय सर्व श्यामड़ा मर विनाशनाय ओम राम ह्रीं ब्रह्म रहास्य औसा नमः। सर्व देश चतुर्वेद संशय तथर्व सर्व विश्व तथैव शांतिधारकर्ता परिवार श्री ईमान संदीप जी संस्कृति संस्कार जी अजनौर सुंदर निवासन परिवार से श्रीमान गौरव जैन जी रजनी जैन जी मेरू जैन जी की सफल यात्रा हेतु सब संस्थान वेदन परिवार समस्त ज्ञानदान गुरुकुल परिवार है अभिषेक जी जी मवई सुंदर निवासन परिवार से रिंकी जी मंजू जी सविता जी सुनीता जी एवं समस्त ज्ञानदान गुरुकुल परिवार से व्याधिं दिनंतो व्याधिं दिनंतो व्याधिं दिनंतो सर्व शांतिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु सर्व स्वाहा स्वाहा स्वाहा। शांति शिरोधृत जिनेश्वरि शासिनानां शांति निरंतर तपो भूयभावितानां शांति कसाय जय जुम्बिति विवानां शांति स्वभाव महिमानवपागतानां सम्पूजिकानां प्रतिपालिकानां यतेन्द्र सामान्य तपोधनानां देशाष्टि राष्ट्रस्य पुरुषराज्ञाय करोतु शांति भगवै जिनेन्द्रं करोतु शांति भगवै जिनेन्द्रं करोतु शांति भगवै जिनेन्द्रम्।